तस्य देवधारणो भूयासम् शरीरम् मे विदर्शनम् जिह्वा मे मधुमत्तमा कर्णाभ्याम् भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया पीडः श्रुतम् मे गोपाय ॐ शान्ति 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 नमो पृथिव्यै नमो षधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ विष्णु दयोजसेवा वर्धन्तु माङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे मानश्च मे ध्यानश्च मे सुश्च मे पञ्चमहाधीतञ्च मे वाक्च मे मनश्च मे